श्रीगुरुभ्यो नमः। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। द्वितीयाध्यायस्य प्रथमे पादे तृतीयम् अधिकरणं तानि द्वैधाधिकरणम्। अस्माभिः न्यायप्रकाशे अर्थसंग्रहे वा अयं विषयः पठितः वर्तते एव। कः विषयः? अङ्गं द्विविधं वर्तते, सन्निपत्योपकारकम् आरादुपकारकम् इति अयं विषयः अस्माभिः पठितः अस्ति किल। सः विषयः अस्मिन्नेव अधिकरणे निरूपितः। अत्र निरूपितं विषयमेव तत्र निरूपयति ग्रन्थकारः। अतएव अधिकरण संज्ञा किमस्ति इति पश्यन्तु। तानि द्वैधाधिकरणं। तानि इत्युक्ते अङ्गानि, द्वैधम् इत्युक्ते द्विविधम् इत्यर्थः। तदस्मिन् अधिकरणे निरूप्यते। अत्र द्वौ श्लोकौ वर्तेते। अवघातादिना पूर्वम् उत्पाद्यं विद्यते नव यजत्यादिवदस्त्येव वाक्यवैयर्थ्यमन्यथा दृष्टे तुष विमोके तु नापूर्वं द्रव्यतन्त्रतः स्याद्यजत्यादिवैषम्यं नियमापूर्वकृद्वचः। अस्य अधिकरणस्य प्राक् भावार्थाधिकरणम् एवं अपूर्वाधिकरणं च वर्तते। भावार्थाधिकरणे तु धात्वर्थस्यैव अपूर्वजनकत्वम् उक्तम्। ततः परम् अपूर्वाधिकरणे अपूर्वमेव अस्ति न वा इति आशङ्क्य अपूर्वम् इति कश्चन पदार्थः वर्तते, व्यापारः इति निरूपितम्। अधुना सर्वत्र धात्वर्थस्य अपूर्वजनकत्वं नास्ति। क्वचित् अपूर्वं विना अपि धात्वर्थस्य व्यापारः वर्तते। अर्थात् तत्र अपूर्वस्य व्यापारत्वेन अपेक्षा नास्ति इति निरूप्यते। कीदृशस्थले इत्युक्ते यत्र धात्वर्थः प्रधानं न भवति, द्रव्योद्देशेन काचन क्रिया विधीयते, तादृशस्थले अपूर्वं नापेक्षितं। तदपि क्वचित् अपूर्वम् अपेक्षितं भवति, क्वचित् नापेक्षितं भवति। तादृशं स्थलं किमिति अग्रे चिन्तयिष्यते। तथा च किं जातम् अस्मिन् अधिकरणे किं निरूप्यते इत्युक्ते क्वचित् अपूर्वं नापेक्षितं, क्वचित् अपूर्वजनकत्वं धात्वर्थस्य नास्ति इति पूर्वाधिकरणेन ततः प्राग् अधिकरणेन वा यः विषयः निरूपितः तस्य अपवादः क्रियते इति कृत्वा आपवादिकी संगतिः अस्ति। कथमिति अधिकरण विषयनिरूपणेन सर्वं समञ्जसं भवति। पश्यन्तु। दर्शपूर्णमासयोः श्रूयते। किं श्रूयते? व्रीहीन् अवहन्ति, तण्डुलान् पिनष्टि इति। तत्र अवघातपेषणे अपूर्वजनके अवघातः पेषणञ्च। अवघातः इत्युक्ते धात्वर्थः व्यापारः एवं पेषणम्, इदं द्वयमपि अपूर्वं जनयति इति पूर्वपक्षी कथयति। किमिव विहित तत्र आदौ प्रमाणं प्रदर्शयति, अनुमानं प्रमाणं प्रदर्शयति। कस्मिन् विषये अनुमानं प्रदर्शयति इत्युक्ते धात्वर्थः अपूर्वजनकः इत्यस्मिन् विषये अनुमानं प्रमाणं प्रदर्शयति, अनुमानस्वरूपं कथयति। पश्यन्तु। अवघातपेषणे अपूर्वजनके अवघातपेषणे इत्यनेन पदेन तत्र पक्षः प्रदर्शितः। किं साध्यते? तत्र अपूर्वजनकत्वं साध्यते। यथा वा पर्वतः वह्निमान् धूमात्
इति उच्यते किल। तत्र पर्वतः इति शब्देन पक्षनिर्देशः क्रियते। वह्निमान् इत्यनेन तत्र वह्निः साध्यते। अनन्तरं धूमात् इति पञ्चम्यन्तपदेन हेतुः कथ्यते। तदनन्तरं यथा महानसम् इति दृष्टान्तः। इति अवयवाः भवन्ति किल, तद्वदेव अत्रापि उच्यते। पश्यन्तु, अवघातपेषणे पक्षनिर्देशः अपूर्वजनके साध्यम्। अपूर्वजनकत्वम् अत्र साध्यते। केषाम् अपूर्वजनकत्वं साध्यते? अवघातपेषणयोः। हेतुः कः? विहितधात्वर्थत्वात्। केवल धात्वर्थत्वं हेतुः न भवति, व्यभिचरिता भवति। व्यभिचरितः हेतुः भवति। कुतः? पश्यन्तु, रामः गच्छति, रामः पठति इत्यपि उच्यते। तत्रापि धात्वर्थः कश्चन वर्तते। अथापि तादृशस्थले धात्वर्थस्य अपूर्वजनकत्वं नास्ति, न अङ्गीक्रियते। तर्हि कीदृशस्थले धात्वर्थस्य अपूर्वजनकत्वम् इत्युक्ते श्रुतिवाक्यस्थधात्वर्थस्यैव विहितधात्वर्थस्यैव। तत्रापि श्रुतिवाक्यस्य इति सामान्यतया वक्तुं न शक्यते। विधायकं यद्वाक्यं तत्र श्रूयमानः यः धातुः तद्वाच्यः यः धात्वर्थः तस्यैव धात्वर्थस्य अपूर्वजनकत्वम्। तथा च हेतुः कीदृशः अपेक्षितः? विहितधात्वर्थः अपेक्षितः। तदेव अत्र उच्यते विहितधात्वर्थत्वात् इति हेतुः। दृष्टान्तः कः? यजत्यादिधात्वर्थवत् दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र यज धातुना यः धात्वर्थः उच्यते दर्शपूर्णमासयागः, तस्य अपूर्वजनकत्वं वर्तते। आदिशब्देन अग्निहोत्रं जुहुयात् स्वर्गकाम इत्यत्र हु धातुः ग्राह्यः। एवं तत्र तत्र यः धातुः वर्तते सः ग्राह्यः। प्रायशः इदं द्वयमेव अङ्गीकर्तुं शक्यते। कदाचित् निर्वपेत् इत्यत्र निर्वपतिनापि लक्ष्यते किल। लक्ष्यते इत्युक्ते अयमेव यागः इत्येव लक्ष्यते। अतः आदिशब्देन प्रायशः हु धातुः ग्राह्यः। हु धातोः यः अर्थः सः ग्राह्यः। तर्हि तत्रापि हु धातुना यः अर्थः होमः उच्यते, धात्वर्थः उच्यते, तस्य फलजनकत्वम् अस्ति। अन्यथा अग्निहोत्र होमेन कथं स्वर्गः जायते? अग्निहोत्रं जुहुयात् स्वर्गकाम इत्यत्र स्वर्गः अग्निहोत्र होमस्य फलत्वेन निर्दिष्टः वर्तते। तत्र अपूर्वम् अन्तरा धात्वर्थः होमः न स्वर्गं जनयेत्। तथा च यजत्यादिधात्वर्थवत् इति दृष्टान्तः। अनेन अनुमानेन पूर्वपक्षिणा किं साधितम् इत्युक्ते अपूर्वजनकत्वं विहितधात्वर्थानां निरूपितम्। विपक्षे विधिवाक्य वैयर्थ्यरूपः बाधकः तर्कः अवगन्तव्यः। विपक्षे इत्युक्ते ये धात्वर्थस्य अपूर्वजनकत्वं न अङ्गीकुर्वन्ति सिद्धान्तिनः इत्यर्थः। सिद्धान्तिनः प्रकृतस्थले व्रीहीन् अवहन्ति इत्यत्र, एवं किं व्रीहीन् पेषयति पिनष्टि इत्यत्र वा अपूर्वजनकत्वं धात्वर्थस्य न अङ्गीकुर्वन्ति। अतः एतादृशस्थले ये न अङ्गीकुर्वन्ति सिद्धान्तिनः तेषां पक्षे विपक्षे यथा वा अस्माभिः दृष्टान्तः कश्चन प्रदर्शितः चेत् सः सपक्षः भवति। एवं यत्र वह्निर्नास्ति तादृशं स्थलं प्रदर्श्यते किल, पर्वतो वह्निमान् इत्यत्र ह्रदः इति, सः विपक्षः भवति। तद्वत् प्रकृतस्थले विपक्षः इति पूर्वपक्षिणा कस्य मतम् उच्यते? सिद्धान्तिनः यन्मतं वर्तते अवघातपेषणादि न अदृष्टं जनयति इति तत्पक्षः स्वीकर्तव्यः। तस्मिन् पक्षे विधिवाक्य वैयर्थ्यरूपः बाधकः तर्कः अवगन्तव्यः। पश्यन्तु, अवघातः अदृष्टं न जनयति इति सिद्धान्ती कथयति इति चिन्तयन्तु। पूर्वपक्षी किं कथयेत्? यदि अवघातः अर्थात धात्वर्थः अपूर्वं न जनयेत् तर्हि तज्जन्यं फलं किमपि न स्यात्। तर्हि तेन किं भवेत्?
तस्य अवघातस्य विधायकं यद्वाक्यं व्रीहीन् अवहन्ति इति वाक्यं तद्वाक्यं व्यर्थं स्यात् इति उत्तरं वदेत्। जडिति अस्माभिः पुनः वक्तुं शक्यते वा सिद्धान्तिना अस्तु वैयर्थ्यमस्तु व्रीहीन् अवहन्ति व्रीहीन् पिनष्टि इत्यादीनां वाक्यानां वैयर्थ्यम् अस्तु इति वक्तुं न शक्यते। अतः अतएव सः वदति बाधकः तर्कः वर्तते। तर्कः इत्युक्ते अयमेव अधुना पूर्वपक्षिणा किञ्चित् उक्तं किल, यदि अवघातेन अदृष्टं न जायते तर्हि अस्य वाक्यस्य वैयर्थ्यं स्यात् इति यदुक्तम् अयमेव तर्कः। एतदुपरि सिद्धान्तिना अस्य वाक्यस्य वैयर्थ्यमस्तु इति इष्टापत्तिः प्रदर्शयितुं न शक्यते इति स्थितिः। तदेव अत्र उच्यते तुषविमोक विपक्षे विधिवाक्य वैयर्थ्यरूपः बाधकः तर्कः अवगन्तव्यः इति एतावत्पर्यन्तं पूर्वपक्षिणा कश्चन अभिप्रायः कश्चन पक्षः निरूपितः। तुषविमोकचूर्णत्वयोः दृष्टप्रयोजनयोः लोकसिद्धत्वेन तादर्थ्ये अवघातपेषणयोः विधिः व्यर्थः स्यात्। तत्र तर्कः कश्चन प्रतिपादितः किल, यदि अवघातात् अदृष्टं न जायते तर्हि तद्विधायकवाक्यस्य वैयर्थ्यम् इति। तत्र कश्चन संशयः भवितुमर्हति सिद्धान्तिपक्षतः। कः संशयः? वैयर्थ्यं नास्ति भोः, अवघातेन तत्र तुषविमोकः भवति किल प्रयोजनं, तदर्थम् अनेन व्रीहीन् अवहन्ति इति वाक्येन अवहरणं विधीयते चेत् तर्हि तद्वाक्यस्य कथं वैयर्थ्यं भवेत्? वैयर्थ्यं तु नास्ति इति कः पृच्छेत्? एवं पूर्वपक्षी न सिद्धान्ती पूर्वपक्षिणं पृच्छेत्। तत्सर्वं मनसि निधाय पूर्वपक्षी उत्तरं वदति, किञ्चित् प्रयोजनं भवता उच्यते, परन्तु तादृश प्रयोजनाय वेदेन अवघातः विधातव्यः वा? तत् स्वयं लोके अवगम्यते किल, अवहरणेन तुषविमोकः भवति इति लोके सर्वैः अयं विषयः अवगतः एव वर्तते। एतदर्थं विधिवाक्यम् इति चेत् तद् विधिवाक्यं व्यर्थमेव। भोजनं कर्तव्यं किं क्षुद् निवारणार्थं भोजनं कर्तव्यम् इति वेदेन वक्तव्यं वा? भोजनं विधातव्यमस्ति वा इति चेत् न। अन्वयव्यतिरेकाभ्यामेव इदं सर्वं ज्ञायते, लौकिकप्रमाणेन अवगम्यते। अतः एतादृशविषये विधिः प्रवर्तते चेत् तस्य वैयर्थ्यं तु अस्ति एव इति पूर्वपक्षी सिद्धान्तिनं वदति। तुषविमोक चूर्णत्वयोः दृष्टप्रयोजनयोः लोकसिद्धत्वेन तादर्थ्ये तदर्थतया इत्युक्ते तुषविमोकार्थतया वा पेषणार्थतया वा अवघातपेषणयोः विधिः व्यर्थः स्यात्। तस्मात् अस्ति अपूर्वम् इति प्राप्ते सिद्धान्तः उच्यते दृष्टफले संभवति अपूर्वं न कल्पनीयम्। यजत्यादि दृष्टान्तस्तु विषमः। आदौ कश्चन विषयः अस्माभिः अयमपि विषयः असकृत् दृष्टः, दृष्टे फले संभवति अदृष्टस्य कल्पना अन्याय्यम् इति अस्माभिः असकृत् पठितमेव। अत्र किं दृष्टं फलम्? अवघातस्य तुषविमोकः दृष्टं फलं, पेषणस्य चूर्णीकरणं तण्डुलस्य तत् प्रयोजनं वर्तते। तर्हि पूर्वपक्षिणा एकम् अनुमानं प्रदर्शितं किल, यजतिवत् इति दृष्टान्तोऽपि प्रदर्शितः। सः दृष्टान्तः विषमः। तदेव अत्र वदति यजत्यादि दृष्टान्तस्तु विषमः। तत्र हि क्रियाप्राधान्येन द्रव्यपारतन्त्र्य अभावात् अपूर्व साधनत्वं क्रियया युक्तम्। पश्यन्तु, अग्निहोत्रं जुहोति इत्यत्र वा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र वा पश्यन्तु,
क्रियायाः प्राधान्यं वर्तते किमपेक्षया द्रव्यापेक्षया न तु फलापेक्षया तत्र दर्शपूर्णमासयोः द्रव्यं यद्यदस्ति प्रोडाशः वा दधि पयः इति एतत् सर्वापेक्षया धात्वर्थस्य प्राधान्यं वर्तते एवमेव अग्निहोत्रं जुहोति इत्यादिषु स्थलेषु अपि दध्याद्यपेक्षया होमादेः धात्वर्थस्य प्राधान्यं वर्तते तदेव अत्र वदति तत्र हि इत्युक्ते दर्शपूर्णमासादिषु क्रिया प्राधान्येन द्रव्य पारतन्त्र्य अभावात् द्रव्य पारतन्त्र्यं नाम किम् अस्ति इति चेत् पश्यन्तु द्रव्योद्देशेन क्रिया विहिता इति चिन्तयतु प्रकृतस्थले तथैव वर्तते व्रीहीन् उद्दिश्य अवहरण क्रिया विहिता तर्हि द्रव्यार्था क्रिया विहिता वर्तते चेत् द्रव्य पारतन्त्र्यं वर्तते अस्याः क्रियायाः इत्यर्थः तदर्थतया विहितं तदर्थत्वं वर्तते किल तदेव अत्र पारतन्त्र्यम् इत्युच्यते दर्शपूर्णमासस्थले वा अग्निहोत्रस्थले वा तथा नास्ति धात्वर्थस्य द्रव्य पारतन्त्र्यं नास्ति तदेव अत्र उक्तं क्रिया प्राधान्येन द्रव्य पारतन्त्र्य अभावात् अपूर्व साधनत्वं क्रियायाः युक्तम् अपूर्व साधनत्वं अपूर्व जनकत्वं क्रियायाः युक्तं वर्तते तत्र युक्तं परन्तु प्रकृतस्थले युक्तं वा इति चेत् तद्वदति इह तु व्रीहीन् इति कर्मकारक विभक्त्या पश्यन्तु व्रीहीन् इत्यत्र द्वितीया विभक्तिः वर्तते सा विभक्तिः किं करोति सा विभक्तिः कुत्र योजिता व्रीहि प्रातिपदिकानन्तरं योजिता तर्हि व्रीहेः कर्मत्वं बोधयति उद्देश्यत्वं बोधयति व्रीहीन् इति कर्मकारक विभक्त्या व्रीहीणां ईप्सितत्वमेव प्राधान्य अवगमात् व्रीहीणामेव प्राधान्यं वर्तते क्रियायाः एतादृशस्थले द्रव्यपारतन्त्र्यं प्राधान्य अवगमात् द्रव्यपरतन्त्रः अवघातः द्रव्ये एव किं करोति अतिशयं कुर्यात् किमपि संस्कारं जनयति इत्यर्थः न तु अपूर्वं जनयति दर्शपूर्णमासस्थले यथा वा धात्वर्थः अपूर्वजनकः अभवत् तद्वत् प्रकृतस्थले धात्वर्थः अपूर्वजनकः न भवति न तु अपूर्वं जनयति न च विधिवैयर्थ्यं अस्तु व्रीहीन् प्रोक्षति इत्यत्र तत्रापि तथैव अपूर्वजनकं वर्तते तदस्ति मया आरम्भे एव उक्तं सर्वत्र द्रव्योद्देशेन क्रिया विहिता चेत् अदृष्टमेव प्रयोजनम् इति नास्ति क्वचिद् वर्तते इति प्रोक्षणादिस्थले तु तत्रापि अतिशयं किञ्चित् इत्युक्ते तत्र संस्कारः जायते इति अङ्गीकर्तव्यं तत्तु अदृष्टमेव जनयति यत्र दृष्टं प्रयोजनं लभ्यते तत्र तत् स्वीकर्तव्यम् अत एव तद्वाक्यम् अत्र न गृहीतम् अत एव आरम्भे मया उक्तम् इदं स्मर्यते वा स्मर्यते पङ्क्तिशः वाक्यानि सर्वाणि एतदेव प्रतिपादयति खलु तस्मात् तथा नास्ति यत् सम्यक् प्रश्नस्तु समीचीनः क्लेशो नास्ति समीचीनः प्रश्नः यत्र अपूर्वम् अपेक्षितं तत्र जनयति यत्र नापेक्षितम् अत एव दृष्टफले सम्भवति इत्युक्तम् तत्र व्रीहीन् प्रोक्षति इत्यत्र दृष्टं फलं न सम्भवति अतः अदृष्टमेव अङ्गीकर्तव्यम् भवदीयः प्रश्नः समीचीनः समानस्वरूपं वर्तते वाक्ययोः इति कृत्वा तथा प्रश्नः अग्रिमाधिकरणे प्रायशः अयमेव विषयः निरूप्यते पश्यन्तु अधुना न च विधिवैयर्थ्यम् इत्यारब्धं न च विधिवैयर्थ्यम् अर्थात् किमर्थम् इदं पृच्छति इत्युक्ते लौकिकप्रमाणेनैव इदम् अवगम्यते किल अवहरणेन तुषविमोकः सम्पाद्यः इति अवगम्यते एतदर्थं विधिः किमर्थम् अपेक्षितः इति पूर्वपक्षिणा पृष्टमासीत् तस्य उत्तरमुच्यते विधिवैयर्थ्यं नास्ति
नख निर्भेदादिना अपि तुषविमोक संभवे अपि नख निर्भेदनादिना अर्थात उपायांतरेणापि तुषविमोक संभवे अवघातेनैव असौ कर्तव्यः इति यः नियमः तस्य नियमस्य अपूर्व हेतुत्वेन विधेयत्वात्। पश्यन्तु, अत्रापि अपूर्वम् उत्पद्यते, परन्तु व्रीहिषु अवहरणेन अवहरणात् किञ्चित् अपूर्वं न जायते, परन्तु अवहरणेनैव तुषविमोकः सम्पादनीयः इति कश्चन नियमः अस्ति किल, तस्य नियमस्य अनुष्ठानेन नियमजन्यं किञ्चित् अपूर्वं भवति। धात्वर्थस्य यद्यपि अपूर्वजनकत्वं नास्ति, परन्तु नियमस्य वर्तते। नियमस्य वर्तते इत्यस्य अभिप्रायः कः? एतादृश अवहरणरूप नियमः आदृतः किल, सः अन्ततो गत्वा अवघातद्वारा एव अपूर्वं जायते, परन्तु अपूर्वजनकत्वं साक्षात् अवहरणस्य नास्ति। सम्यक् इदम् अवगतं वा? अतिव्याप्ति वराद किमिति अतिव्याप्तिः? एकवारं धात्वर्थेनैव अपूर्वं बोध्यते इति। अपूर्वं जायते इत्येव अङ्गीक्रियते अन्ततो गत्वा इति किल? இதுக்கு முன்னாடி அபூர்வாதிகரணத்துல அது முன்னாடி அந்த பிரதிபத பாவாதிகரணத்துல தாத்வர்த்தத்தினாலதான் அபூர்வம் சொல்றோம் அப்படின்னு சொல்றோம் இல்லையா? सम्यक् सम्यक्। अधुना मया किम् उक्तम् एकवारं पुनः वदामि, पश्यन्तु। अत्र व्रीहीन् अवहन्ति इति उक्तं किल, परन्तु धात्वर्थेन अवहननेन किं न जायते इत्युक्तम्? अपूर्वं न जायते इति। अपूर्वं न जायते, परन्तु नियमेन जायते इत्युक्तं। तत्रैव भवतां प्रश्नः, नियमेन जायते इत्युक्ते धात्वर्थातिरिक्तेन अपूर्वं जायते इत्येव किल अर्थः। तर्हि पूर्वाधिकरणेषु धात्वर्थेनैव अपूर्वम् इति यदुक्तं तस्य भङ्गः जातः इति किल प्रश्नः। समीचीनः प्रश्नः, परन्तु पश्यन्तु, अत्र नियमेन अदृष्टं जायते उच्यते किल। नियमेन जायते इत्युक्ते नियमविधि विहितस्य अनुष्ठानेन। नियमविधिना किं विधीयते? अवहरणमेव कार्यम् इति। तर्हि तत्रापि अवहरणेनैव अपूर्वं जायते, परन्तु तद् अपूर्वं। तर्हि को भेदः इत्युक्ते पश्यन्तु, अग्निहोत्रं जुहोति इति वाक्यं स्वीकुर्मः, तत्र अपूर्वं जायते। केन जायते? अग्निहोत्र अनुष्ठानेन, अग्निहोत्र होमेन, अर्थात् धात्वर्थेन। अत्रापि व्रीहीन् अवहन्ति इत्यत्र नियमविध्याश्रयणेन अपूर्वं जायते। तत् केन जायते इत्युक्ते धात्वर्थेनैव। अन्ततो गत्वा उभयत्र धात्वर्थेनैव अपूर्वं जायते। तर्हि को भेदः इति प्रश्नः भवति किल। परन्तु पश्यन्तु, अत्र अवघातेनैव अपूर्वम् उत्पादितम् इति न, केवल धात्वर्थेन इति न, नियमाश्रितेन इति वक्तव्यम्। इति वैलक्षण्यं वर्तते किल। इदं वैलक्षण्यम् आदायैव अस्माभिः किं क्रियते? अत्र पश्यन्तु, सम्यक् अवगमयितुं शक्यते। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र धात्वर्थस्य किमपि दृष्टं प्रयोजनं वर्तते वा? नास्ति। परन्तु अत्र धात्वर्थस्य साक्षात् प्रयोजनं किम्? अर्थात् नियमादिकम् अनाश्रित्य आलोचयामश्चेत् धात्वर्थस्य साक्षात् प्रयोजनं किम्? तुषविमोकः। अतएव तदादाय अस्माभिः चिन्त्यते धात्वर्थस्य अपूर्वजनकत्वम् अस्ति न वा इति। केवलं धात्वर्थस्य साक्षात् प्रयोजनं किम् इति आदाय विचारः क्रियते। यदि नियमादिकं सर्वम् आलोच्य क्रियते, विचारः क्रियते, तर्हि किं भवति? अत्रापि समानमेव भवति। अवघातात् अदृष्टम् उत्पद्यते किञ्चित् इत्येव भवति। अन्ततो गत्वा अस्माभिः तादृश अवस्थायां स्थित्वा विचारः न क्रियते। ततः प्राक्, नियमाश्रयणात् प्राक्
साक्षात् धात्वर्थेन किं जायते इति विचारः क्रियते। तदवस्थायां धात्वर्थेन किं जायते? अदृष्टं जायते वा तुषविमोहकरूपं दृष्टं फलं जायते वा? धात्वर्थेन उभयमपि जायते। दृष्टं फलं जायते। अन्ते गत्वा नियमाश्रयणात् प्राक् अहं चिन्तयन् अस्मि अधुना दृष्टं प्रयोजनं भवति। यद् दृष्टमेव प्रयोजनं जायते। तदादा एव अस्माभिः वक्तव्यं किमिति प्रकृतस्थले धात्वर्थस्य अपूर्वजनकत्वं नास्ति किन्तु दृष्टमेव फलं तुषविमोहकरूपं फलं जायते इति वक्तव्यम्। अनन्तरं नियमाश्रयणं यदा क्रियते तदानीं तु अपूर्वम् उत्पद्यते एव। तत् अपूर्वं किं प्रयुक्तम्? अपूर्वं धात्वर्थः प्रयुक्तं वा नियमप्रयुक्तं वा? नियमप्रयुक्तं। नियमप्रयुक्तम्। अत एव तादृश अपूर्वजनकत्वं यद्यपि धात्वर्थस्य वर्तते अथापि धात्वर्थात् तज्जातम् अपूर्वम् इति साक्षात् नोच्यते। कुतः? किं प्रयुक्तं तद् अपूर्वम् इत्युक्ते नियमप्रयुक्तं। यत्र अपूर्वस्य आरम्भः वर्तते तदेव उच्यते। अहम् एकं दृष्टान्तं वदामि। अस्माभिः अङ्गत्वबोधकप्रमाणेषु विचारः यदा कृतः तदानीं किम् उक्तं? प्रकरणम् इति चिन्तयतु। प्रकरणप्रमाणं क्वचित् विनियोजकं भवति इति उक्तं चेत् साक्षात् तत् प्रकरणं प्रमाणं विनियोजकं भवति वा अथवा स्वपूर्ववृत्तिप्रमाणं कल्पयित्वा अनन्तरं तद् विनियोजकं भवति वा? कल्पयित्वा श्रुतिलिङ्गवाक्य कल्पयित्वा एव। तर्हि अन्तिमं यत् प्रमाणम् अस्ति तदपि वा स्वीक्रियतां। तदानीमपि अस्माभिः श्रुतिः कल्पनीया एव। तर्हि सर्वत्र श्रुतिरेव एकं प्रमाणम् इति वक्तुं शक्यते न वा? अङ्गत्वबोधकं प्रमाणम् एकमेव, श्रुतिः एव इति वक्तुं शक्यते न वा? कुतः? सर्वत्र श्रुतिं कल्पयित्वा एव किल अन्ततो गत्वा विनियोगः क्रियते। परन्तु अस्माभिः तथा उच्यते वा? नैव उच्यते। कुतः तथा नोच्यते इत्युक्ते अङ्गत्वम् आदौ कुत्र ज्ञातं, केन अवगतं, केन प्रमाणेन? प्रकरणप्रमाणेन वा? तर्हि प्रमाणेन किं प्रयाजस्य दर्शपूर्णमासाङ्गत्वम् आदौ अवगतं। ततः परं वाक्यं कल्पयित्वा लिङ्गं कल्पयित्वा श्रुतिं कल्पयित्वा सर्वं कल्पयित्वा विनियोगः क्रियते। यद्यपि मध्ये सर्वाणि प्रमाणानि कल्प्यन्ते अथापि आरम्भस्तु अस्यैव। अतः तत्र किं व्यवहारः? कः व्यवहारः अस्माभिः क्रियते? प्रकरणप्रमाणेन अत्र विनियोगः इति उच्यते। यथा वा लौकिक व्यवहारेषु कश्चन चतुर्थस्तरे विद्यमानः किञ्चित् अन्विष्य किञ्चित् समीचीनं किमपि अन्विषति, तेन स्वयं प्रभुत्व सर्वकारस्य सविधे दातुं न शक्यते। मध्ये विद्यमानानां सविधे गत्वा सर्वं विनिवेद्य अनन्तरमेव दातव्यं चेत् तस्य क्रेडिट् न भवति इति वक्तुं न शक्यते, तस्यैव भवति। तद्वत् प्रकृतस्थले अपि अनेन किम् अवगन्तव्यम्? अत्र अपूर्वं किं प्रयुक्तम् आरभ्यते इत्युक्ते नियमप्रयुक्ततया आरभ्यते। अत एव नियमेन अदृष्टं जायते इत्युच्यते। नियमेन इत्युक्ते नियमः कः अस्ति? अवहरणेनैव इति। तत्रापि क्रिया अपेक्षिता अपूर्वजननार्थं, परन्तु साक्षात् तस्य फलं नास्ति। इदम् अपूर्वं धात्वर्थस्य साक्षात् फलं नास्ति। सम्यक् अवगतं किल अधुना? अवगतम्। पश्यन्तु, न च विधिवैयर्थ्यं नख निर्भेदनादिना तुषविमोक संभवे अपि अवघातेनैव असौ कर्तव्यः इति यः नियमः तस्य नियमस्य, पश्यन्तु, तस्य नियमस्य अपूर्व हेतुत्वेन विधेयत्वात्। तर्हि अपूर्व हेतुत्वं कस्य वर्तते? नियमस्य वर्तते, परन्तु अपूर्वं धात्वर्थेनैव जायते। स्पष्टमिदम् अवगतं किल? तस्मात् न अस्ति अवघातादिजन्यम् अपूर्वम् इति एतावता तत्र अधिकरणविषयः निरूपितः।
अवघातादिना पूर्वम् उत्पाद्यं विद्यते न वा? अवघातादिना अपूर्वम् उत्पाद्यं किञ्चित् अस्ति न वा इति संशयः। यजत्यादिवदस्त्येव इति पूर्वपक्षः। अन्यथा किं भवेत्? वाक्यवैयर्थ्यमन्यथा यदि अपूर्वं नाङ्गीक्रियते तर्हि वाक्यवैयर्थ्यं। कथम्? अवघातस्य तुषविमोकार्थत्वं लौकिकप्रमाणेन अवगम्यते इति कृत्वा एतावत्पर्यन्तं पूर्वपक्षः। दृष्टे तुषविमोके तु नापूर्वं द्रव्यतन्त्रतः दृष्टे फले संभवति। कीदृशफले? तुषविमोकरूपे दृष्टे फले संभवति, न अपूर्वं भवति। धात्वर्थतः न अपूर्वं भवति। कुतः? अत्र प्रकृतस्थले धात्वर्थः द्रव्यपरतन्त्रः वर्तते। स्यात् यजत्यादि वैषम्यं। भवता पूर्वपक्षिणा यजत्यादिवत् इत्युक्तं तत् विषमः दृष्टान्तः भवति, न समः दृष्टान्तः। समीचीनः दृष्टान्तो नास्ति, विषमः। नियमापूर्वकृद्वचः। नियम अत्र वैयर्थ्यं कथं वार्यते सिद्धान्तिना इत्युक्ते नियमः आश्रियते, अर्थात् अवघातेनैव तुषविमोकः सम्पाद्यः न तु उपायान्तरेण इति अत्र गुरुमतम् आह। द्वितीयां सक्तुवद्भङ्क्त्वा नियोगेन्वीयतां क्रिया साक्षादिति न मन्तव्यं दृष्टस्यात्रोपपत्तितः। पश्यन्तु, एकं स्थलं सिद्धवत्कृत्य वदति। सक्तून् जुहोति इति वर्तते। सक्तुः इत्युक्ते ज्ञायते किल? चूर्णं, गोधूमचूर्णं वा तथा, अथवा तण्डुलचूर्णं वा तादृशं किञ्चित् सक्तवः इत्युच्यते। सक्तून् जुहोति। अत्र सक्तून् इति द्वितीयान्तं पदं वर्तते। तेन किम् अवगम्यते? होमेन सक्तवः संस्कर्तव्याः। यथा व्रीहीन् प्रोक्षति इत्यत्र प्रोक्षणेन व्रीहीणां संस्कारः जायते। एवमेव अस्माभिः प्राग् दृष्टं किल? व्रीहीन् अवहन्ति इत्यत्र अवहरणेन व्रीहिषु कश्चन संस्कारः जायते। संस्कारः तत्र साक्षात् नास्ति, व्रीहीन् प्रोक्षति इति तु समीचीनम् उदाहरणं। तद्वत् प्रकृतस्थले अपि व्रीहीन् सक्तून् जुहोति इत्यत्र होमेन सक्तवः संस्कर्तव्याः इत्यर्थः वाक्यस्य दर्शनेन प्रतीयते, यथा श्रुतार्थः प्रतीयते। सक्तून् जुहोति इत्यत्र द्रव्यप्राधान्यं परित्यज्य द्वितीयायाः भङ्गं कृत्वा क्रियाप्राधान्याय सक्तुभिर्जुहोति इति तृतीयात्वेन विपरिणामः वक्ष्यते। अधुना मया उक्तं, किमुक्तं? सक्तुद्देशेन होमः विहितः, होमेन सक्तुषु संस्कारः जायते इति वाक्यदर्शनेन कश्चन अर्थः बुद्धः भवति इति। परन्तु एतादृश अर्थवर्णनं कर्तुं न शक्यते। कुतः इति पश्यन्तु। आदौ अयं नियमः सम्यक् ज्ञातव्यः। येषां पदार्थानां संस्कारः क्रियते तेषाम् अग्रे विनियोगः वक्तव्यः। पश्यन्तु, व्रीहीन् प्रोक्षति इत्यत्र प्रोक्षणेन व्रीहयः संस्कृताः, तर्हि अवश्यं तेषाम् अग्रे विनियोगः वक्तव्यः। कुत्र विनियोगः क्रियते? पुरोडाशार्थं विनियोगः क्रियते। व्रीहिभिर्यजेत इति। तर्हि अनेन किम् अवगम्यते? येषां संस्कारः विहितः तेषां संस्कृतानाम् अग्रे विनियोगः कर्तव्यः। यदि यथाश्रुतार्थमादाय सक्तून् जुहोति इत्यत्र होमेन सक्तवः संस्कर्तव्याः इति वाक्यार्थः क्रियते, तर्हि सक्तूनां संस्कारः भवति वा नाशः भवति वा? नाशः भवति। नाशः एव भवति। अग्नौ प्रक्षेपः क्रियते चेत्
तेषां नाशः एव भवति, तर्हि अग्रे विनियोगः नास्ति। तेन किम् अवगम्यते, होमेन सक्तूनां संस्कारः इति वक्तुं न शक्यते इति अवगम्यते। तद्वशात् किं क्रियते इत्युक्ते सक्तून् इत्यत्र विद्यमान द्वितीयायाः तृतीयार्थः लक्षणया स्वीक्रियते। तेन किं भवति, सक्तुभिर्जुहोति इति भवति। अधुना पश्यन्तु, पूर्वं सक्तून् जुहोति इत्यत्र अस्माभिः किम् उक्तं, होमः अङ्गं, सक्तवः प्रधानम् उद्देश्यम् इत्युक्तम्। अधुना सक्तुभिः यदा विपरिणामः क्रियते तदानीं किं भवति, सक्तवः साधनं, होमः प्रधानं। यथा दध्ना जुहोति इत्यत्र दधि अङ्गं होमः प्रधानम् उद्देश्यमिति तद्वत् जातम्। अधुना विपरिणामः किमर्थं स्वीकृतः इत्युक्ते, एवं विपरिणामे अस्वीकृते वाक्यस्य वैयर्थ्यं स्यात्। अर्थात् संस्कृतानां किं सक्तूनाम् अग्रे विनियोगः एव न स्यात् इति कृत्वा वैयर्थ्यं। सम्यक् अर्थः गृहीतः वा? आमन्न। अत एव विपरिणामः निरूप्यते अग्रे। अयं सिद्धान्तः एव वर्तते। तं सिद्धान्तमादाय प्रकृतस्थलेपि एवमेव वाक्यार्थः वर्णनीयः इति पूर्वपक्षी कथयति। पश्यन्तु, सक्तून् जुहोति इत्यत्र द्रव्यप्राधान्यं परित्यज्य द्वितीयायाः भङ्गं कृत्वा क्रियाप्राधान्याय सक्तुभिर्जुहोति इति तृतीयात्वेन विपरिणामः वक्ष्यते अग्रे। तथा व्रीहिभिः अवहन्ति इति विपरिणामेन प्रधानभूता क्रिया द्रव्यव्यवधानमन्तरेण साक्षादेव नियोगे अन्वेतु। इत्युक्ते व्रीहीन् अवहन्ति इति वर्तते किल, तत्रापि व्रीहीन् इत्यत्र द्वितीयया लक्षणया करणत्वम् उच्यते इति स्वीक्रियताम्। तदानीं वाक्यार्थः कः भवति, व्रीहिभिर् अवहन्ति इति भवति। अवहरणम् अधुना क्रिया प्रधानभूता भवति क्रिया, तदङ्गं भवति व्रीहयः इति भवेत्। तेन को लाभः, एवं कृत्वा किं प्रयोजनमस्ति इति चेत् प्रयोजनमस्ति, मुख्यार्थ अन्वयलाभः भवति क्रियायाः। पश्यन्तु, अग्निहोत्रं जुहोति इत्यत्र धात्वर्थस्य साक्षात् भावनायाम् अन्वयः वा द्रव्यद्वारा वा? साक्षादेव। किं? साक्षादेव। तद्वत् प्राभाकराणां मते अपूर्वस्थाने अस्माभिः नियोगः कश्चन पदार्थः स्वीकृतः, स्मर्यते किल? तेषामपि मते पश्यन्तु, तादृशस्थले क्रियायाः साक्षात् नियोगे अन्वयः, फले अन्वयः। यदि द्रव्य संस्कारत्वेन धात्वर्थः विहितः तर्हि तस्य नियोगान्वयः साक्षात् न भवति, द्रव्यद्वारा भवति। सम्यक् अवगतं वा अधुना? प्राभाकराणां मतं किमस्ति? अग्निहोत्रं जुहोति इत्यत्र प्राभाकराणां मतानुसारेण धात्वर्थस्य साक्षात् नियोगे अन्वयः, अपूर्वस्थाने नियोगः इत्युक्तं किल, तत्र अन्वयः भवति। अस्माभिः इत्युक्ते भाट्टैः यथा आख्यातार्थे अन्वयः इत्युच्यते, तद्वत् तैः अपूर्वे इति न वक्तव्यं, नियोगे अन्वयः सर्वस्यापि इति उच्यते। तर्हि अग्निहोत्रं जुहोति दर्शपूर्णमासाभ्यां यजेत इत्यादिषु धात्वर्थस्य साक्षात् नियोगे अन्वयः साधनत्वेन। सम्यक् अस्ति वा? इदम् अवगम्यते किल? परन्तु यत्र द्रव्यसंस्कारत्वेन धात्वर्थः विहितः तादृशस्थले साक्षात् नियोगान्वयः धात्वर्थस्य न भवति, द्रव्यसंस्कारद्वारा इति उच्यते। इदम् अवगतं वा? तर्हि व्रीहीन् अवहन्ति इत्यत्र
अवहरणक्रियायाः नियोगान्वयः साक्षात् भवति वा द्रव्यद्वारा भवति वा? द्रव्यद्वारा। तत्र यदि अस्माभिः व्रीहिभिर् अवहन्ति इति क्रियते, विपरिणामः क्रियते, तदानीं धात्वर्थस्य साक्षात् नियोगान्वयः वा द्रव्यद्वारा वा? साक्षादन्वयः नियोगे। अयं साक्षादन्वयरूपलाभः वर्तते। अतः सः किं वदति, इदं किमर्थं वदति इत्युक्ते सक्तूञ्जुहोति इत्यत्र विपरिणामे किञ्चित् कारणम् आसीत् किल। किं कारणम्? अग्रे तस्य विनियोगः एव न भवति, संस्कृतस्य द्रव्यनाशः भवति इति कारणमुक्तं। तदुक्त्वा सिद्धान्तिना विपरिणामः अङ्गीकृतः। तद्वत् अयमपि पूर्वपक्षी, प्राभाकरमते विद्यमान पूर्वपक्षी किञ्चित् कारणं वदति विपरिणामे। किं कारणं? साक्षादन्वये लाभः लभ्यते, तद्वशात् अस्माभिः विपरिणामः क्रियते इति वदति। पश्यन्तु, तथा व्रीहिभिर् अवहन्ति इति विपरिणामेण प्रधानभूता क्रिया द्रव्यव्यवधानम् अन्तरेण, द्रव्यव्यवधानं विना साक्षादेव इत्यर्थः, साक्षादेव नियोगे अन्वेतु इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। मैवं वैषम्यात् स्थलद्वयमपि समानं नास्ति। स्थलद्वयम् इत्युक्ते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वा? तद् नास्ति। सक्तुभिर्जुहोति, सक्तुभिर्जुहोति इति यत्र उक्तं, सक्तूञ्जुहोति इति वाक्यस्य विपरिणाम अङ्गीकृत्य तत् स्थलम् एवं इदं च स्थलं, व्रीहीन् अवहन्ति इति स्थलम् उभयं समानं नास्ति। कुतः समानं नास्ति? अस्माभिः पूर्वमेव चिन्तितं, तस्य व्रीहि सक्तूनां प्राधान्ये वाक्यवैयर्थ्यं स्यात्। अत्र तु तथा नास्ति इति उच्यते। पश्यन्तु, मैवं वैषम्यात्, तत्र इत्युक्ते सक्तूञ्जुहोति इत्यत्र होमेन सक्तुषु संस्कारः न संभवति। कुतः? भस्मीभूतानां सक्तूनाम् अन्यत्र विनियोग असंभवात्। एतत् सर्वम् अभिप्रेत्य संस्कारकर्मत्वं परित्यक्तं, सिद्धान्तिना तत्सर्वं परित्यक्तम्। इह तु प्रयोजनं वर्तते, प्रयोजनं नास्ति न। किं प्रयोजनं? दृष्टः तुषविमोकसंस्कारः उपपद्यते। विदुषाणां तेषां पुरोडाशे विनियोगसम्भवात्, अग्रे विनियोगः अपि सम्भवति। भवता दृष्टान्ततया यत् स्थलं प्रदर्शितं तत्र विनियोगः एव न सम्भवति इत्युक्तम्। अत्र तु विनियोगः सम्भवति इति कृत्वा वैषम्यं वर्तते, दृष्टान्तवैषम्यं वर्तते इति। श्लोकः पठ्यते। द्वितीयां सक्तुवद्भङ्क्त्वा, तत्र यथा द्वितीया तृतीयार्थे वर्तते इति विपरिणामः कृतः, तद्वत् अत्रापि विपरिणामं कृत्वा नियोगे अन्वीयतां क्रिया, साक्षात् क्रिया तत्रैव अन्वीयताम् इति पूर्वपक्षः। साक्षात् इति अग्रे तृतीयपादे वर्तते, तत् स्वीकृत्य अन्वयः वक्तव्यः। तर्हि द्वितीयां सक्तुवद् भङ्क्त्वा नियोगे अन्वीयतां क्रिया साक्षात् इति पूर्वपक्षः। इति न मन्तव्यम् इति सिद्धान्तः। कुतः? दृष्टस्य अत्र उपपत्तितः दृष्टप्रयोजनं किञ्चित् वर्तते, अग्रे सक्तूनां विनियोगः अपि भवितुम् अर्हति इति कृत्वा सक्तूञ्जुहोति इति वत् अत्र क्रियाप्राधान्यं न वक्तव्यम् इति एतावता तृतीयम् अधिकरणं समाप्यते। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।